31st shloka. नालं वा नालं वा परोपकारकमिदं परोपकारकमिदं त्वेकं त्वेकं पशूनां पशूनां पते। पते। Full line. नालं वा परमोपकारकमिदं कम त्वेकं पशूनां पते। नालं वा परमोपकारकमिदं त्वेकं पशूनां पते। पश्यन् पश्यन् कुक्षिगतांश्चराचरगणान् कुक्षिगतांश्चराचरगणान् बाह्यस्थितान् बाह्यस्थितान् रक्षितुं। रक्षितुं। Full line. पश्यन् कुक्षिगतांश्चराचरगणान् कम बाह्यस्थितान् रक्षितुं। पश्यन् कुक्षिगतांश्चराचरगणान् बाह्यस्थितान् रक्षितुं। पश्यन् कुक्षिगतांश्चराचरगणान् बाह्यस्थितान् रक्षितुं। सर्वामर्त्य सर्वामर्त्य पलायनौषधम् पलायनौषधम् अतिज्वालाकरम् अतिज्वालाकरं भीकरम् भीकरं। Full line, no comma here. सर्वामर्त्यपलायनौषधम् अतिज्वालाकरं भीकरम्। सर्वामर्त्यपलायनौषध सर्वामर्त्यपलायनौषधम् अतिज्वालाकरं भीकरं। निक्षिप्तं निक्षिप्तं गरलं गरलं गलेन गिलितं गलेन गिलितं नोद्गीर्णमेव नोद्गीर्णमेव त्वया त्वया। Full line. निक्षिप्तं गरलं गलेन गिलितं कम नोद्गीर्णमेव त्वया। निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेव त्वया। With tune. नालं वा परमोपकारकमिदं नालं वा परमोपकारकमिदं त्वेकं पशूनां पते। त्वेकं पशूनां पते। पश्यन् कुक्षिगतांश्चराचरगणान् पश्यन् कुक्षिगतांश्चराचरगणान् बाह्यस्थितान् रक्षितुं बाह्यस्थितान् रक्षितुं। सर्वामर्त्यपलायनौषधम् अतिज्वालाकरं भीकरम्। सर्वामर्त्यपलायनौषधम् अतिज्वालाकरं भीकरम्। निक्षिप्तं गरलं गलेन गिलितं निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेव त्वया नोद्गीर्णमेव त्वया। Full shloka. नालं वा परमोपकारकमिदं त्वेकं पशूनां पते। पश्यन् कुक्षिगतांश्चराचरगणान् बाह्यस्थितान् रक्षितुं। सर्वामर्त्यपलायनौषधम् अतिज्वालाकरं भीकरम्। निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेव त्वया। 32nd shloka. ज्वालोग्रह ज्वालोग्रह सकलामरातिभयदः सकलामरातिभयदः क्ष्वेलः क्ष्वेलः कथं वा त्वया त्वया। Full line. ज्वालोग्रः सकलामरातिभयदः कम। क्ष्वेलः कथं वा त्वया। ज्वालोग्रः सकलामरातिभयदः क्ष्वेलः कथं वा त्वया। दृष्टः। दृष्टः। किं च करे। किं च करे। धृतः। धृतः। करतले। करतले। किं। किं। पक्वजम्बूफलम्। किं पक्वजम्बूफलम्। फुल् लैन्। दृष्टः किं च करे धृतः करतले कॉमा किं पक्वजम्बूफलम्। दृष्टः किं च करे धृतः करतले किं पक्वजम्बूफलम्। जिह्वायां। जिह्वायां। निहितश्च। निहितश्च। सिद्धघुटिका। सिद्धघुटिका। वा। वा। कण्ठदेशे। कण्ठदेशे। भृतः। भृतः। फुल् लैन्। जिह्वायां निहितश्च सिद्धघुटिका कॉमा वा कण्ठदेशे भृतः। जिह्वायां निहितश्च सिद्धघुटिका वा कण्ठदेशे भृतः। किं ते। किं ते। नीलमणिर्विभूषणमयं। नीलमणिर्विभूषणमयं। शम्भो। शम्भो। महात्मन् वद। महात्मन् वद। फुल् लैन्। किं ते नीलमणिर्विभूषणमयं कॉमा शम्भो महात्मन् वद। किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद। विथ् ट्यून्। ज्वालोग्रः सकलामरातिभयदः। ज्वालोग्रः सकलामरातिभयदः। क्ष्वेलः कथं वा त्वया। क्ष्वेलः कथं वा त्वया। दृष्टः किञ्च करे धृतः करतले। दृष्टः किं च करे धृतः करतले। किं पक्वजम्बूफलम्। किं पक्वजम्बूफलम्। जिह्वायां निहितश्च सिद्धघुटिका। जिह्वायां निहितश्च सिद्धघुटिका। वा कण्ठदेशे भृतः। वा कण्ठदेशे भृतः। किं ते नीलमणिर्विभूषणमयं। किं ते नीलमणिर्विभूषणमयं। शम्भो महात्मन् वद। शम्भो महात्मन् वद। फुल् श्लोक। ज्वालोग्रः सकलामरातिभयदः क्ष्वेलः कथं वा त्वया। दृष्टः किं च करे धृतः करतले किं पक्वजम्बूफलम्। जिह्वायां निहितश्च सिद्धघुटिका वा कण्ठदेशे भृतः। किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद। 33rd shloka. नालं वा। नालं वा। सकृदेव। सकृदेव। देव भवतः। देव भवतः। सेवा। सेवा। नतिर्वा। नतिर्वा। नुतिः। नुतिः। फुल् लैन्। नालं वा सकृदेव देव भवतः कॉमा सेवा नतिर्वा नुतिः। नालं वा सकृदेव देव भवतः सेवा नतिर्वा नुतिः। पूजा वा। पूजा वा। स्मरणं। स्मरणं। कथाश्रवणमप्यालोकनं। कथाश्रवणमप्यालोकनं। मादृशां। मादृशां। Full line, no comma here. पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशाम्। पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशाम्। स्वामिन् अस्थिरदेवतानु। स्वामिन् अस्थिरदेवतानु। सरणायासेन। सरणायासेन। We'll join. स्वामिन्नस्थिरदेवतानुसरणायासेन। स्वामिन्नस्थिरदेवतानुसरणायासेन। किं लभ्यते। किं लभ्यते। No comma. स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते। स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते। का वा। का वा। मुक्तिरितः। मुक्तिरितः। कुतो। कुतो। भवति चेत्। भवति चेत्। किं। किं। प्रार्थनीयं। प्रार्थनीयं। तदा। तदा। Full line. का वा मुक्तिरितः कुतो भवति चेत् कॉमा किं प्रार्थनीयं तदा। का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा। With tune. नालं वा सकृदेव देव भवतः। नालं वा सकृदेव देव भवतः। सेवानतिर्वानुतिः। सेवानतिर्वानुतिः। पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशाम्। पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशाम्। स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते। स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते। का वा मुक्तिरितः कुतो भवति चेत्। का वा मुक्तिरितः कुतो भवति चेत्। किं प्रार्थनीयं तदा। किं प्रार्थनीयं तदा। Full shloka. नालं वा सकृदेव देव भवतः। सेवानतिर्वानुतिः। पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशाम्। स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते। का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा। 34th shloka. किं ब्रूमस्तव। किं ब्रूमस्तव। साहसं। साहसं। पशुपते। पशुपते। कस्यास्ति। कस्यास्ति। शम्भो। शम्भो। भवद्धैर्यं। भवद्धैर्यं। चेदृशमात्मनः। चेदृशमात्मनः। स्थितिरियं। स्थितिरियं। We will join. किं ब्रूमस्तव साहसं पशुपते कॉमा। किं ब्रूमस्तव साहसं पशुपते। We have to join till the next line. कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मनः स्थितिरियम्। कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मनः स्थितिरियम्। कॉमा चान्यैः। चान्यैः। कथं लभ्यते। कथं लभ्यते। भ्रश्यद्देवगणं। भ्रश्यद्देवगणं। त्रसन्मुनिगणं। त्रसन्मुनिगणं। नश्यत्प्रपञ्चं। नश्यत्प्रपञ्चं। लयं। लयं। Full line. भ्रश्यद्देवगणं त्रसन्मुनिगणं कोम नश्यत् प्रपञ्चं लयम्। भ्रश्यद्देवगणं त्रसन्मुनिगणं नश्यत्प्रपञ्चं लयम्। पश्यन्निर्भय पश्यन्निर्भय एक एव एक एव विहरत्यानन्द विहरत्यानन्द सान्द्रो सान्द्रो will join विहरत्यानन्द सान्द्रो विहरत्यानन्दसान्द्रो भवान्। भवान्। Last line no comma, full line. पश्यन्निर्भय एक एव विहरत्यानन्द सान्द्रो भवान्। पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान्। With tune. किं ब्रूमस्तव साहसं पशुपते। किं ब्रूमस्तव साहसं पशुपते। कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मनः स्थितिरियम्। कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मनः स्थितिरियम्। चान्यैः कथं लभ्यते। चान्यैः कथं लभ्यते। भ्रश्यद्देवगणं त्रसन्मुनिगणं। भ्रश्यद्देवगणं त्रसन्मुनिगणं। नश्यत्प्रपञ्चं लयम्। नश्यत्प्रपञ्चं लयम्। पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान्। पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान्। फुल् श्लोक। किं ब्रूमस्तव साहसं पशुपते। कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मनः स्थितिरियम्। चान्यैः कथं लभ्यते। भ्रश्यद्देवगणं त्रसन्मुनिगणं नश्यत्प्रपञ्चं लयम्। पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान्। 35th श्लोक। योगक्षेम योगक्षेम धुरन्धरस्य धुरन्धरस्य will join योगक्षेम धुरन्धरस्य योगक्षेम धुरन्धरस्य सकलश्रेयः सकलश्रेयः प्रदोद्योगिनो प्रदोद्योगिनो will join सकलश्रेयः प्रदोद्योगिनो सकलश्रेयः प्रदोद्योगिनो। Full line, no comma here. योगक्षेम धुरन्धरस्य सकलश्रेयः प्रदोद्योगिनो। योगक्षेम धुरन्धरस्य सकलश्रेयः प्रदोद्योगिनो। दृष्टादृष्टमतोपदेशकृतिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः बाह्यान्तरव्यापिनः। Full line. दृष्टादृष्टमतोपदेशकृतिनो कोम बाह्यान्तरव्यापिनः। दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः। सर्वज्ञस्य सर्वज्ञस्य दयाकरस्य दयाकरस्य भवतः भवतः किं किं वेदितव्यं वेदितव्यं मया मया। Full line. सर्वज्ञस्य दयाकरस्य भवतः कम किं वेदितव्यं मया। सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया। शम्भो शम्भो त्वं त्वं परमान्तरङ्ग परमान्तरङ्ग इति मे इति मे चित्ते चित्ते स्मराम्यन्वहम्। स्मराम्यन्वहम्। Full line. शम्भो त्वं परमान्तरङ्ग इति मे कोम चित्ते स्मराम्यन्वहम्। शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम्। With tune. योगक्षेमधुरन्धरस्य सकलश्रेयः प्रदोद्योगिनो। योगक्षेमधुरन्धरस्य सकलश्रेयः प्रदोद्योगिनो। दृष्टादृष्टमतोपदेशकृतिनो। दृष्टादृष्टमतोपदेशकृतिनो। बाह्यान्तरव्यापिनः। बाह्यान्तरव्यापिनः। सर्वज्ञस्य दयाकरस्य भवतः। सर्वज्ञस्य दयाकरस्य भवतः। किं वेदितव्यं मया। किं वेदितव्यं मया। शम्भो त्वं परमान्तरङ्ग इति मे। शम्भो त्वं परमान्तरङ्ग इति मे। चित्ते स्मराम्यन्वहम्। चित्ते स्मराम्यन्वहम्। फुल् श्लोक। योगक्षेमधुरन्धरस्य सकलश्रेयः प्रदोद्योगिनो। दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः। सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया। शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम्।